केन्द्र प्रशासनेन असम ओडिशा पश्चिम बंगाल बिहार झारखंडेषु कोरोना संक्रमणं यथासंभवम् अवरोद्धुं विधीयमानाः सन्नद्धताः सन्ति समीक्ष्यमाणाः। कोरोना संक्रमणस्य द्वितीयां लहरीम् अपास्तुं पञ्चक्षेत्रेषु विशेष कार्यान्वयनाय दीयते बलम्। कोरोना संक्रमणं यथाशक्ति परास्तुं भारताय दीयमानास्ति अजस्रं सहायता विश्वसमुदाय पक्षतः। साम्प्रतं यावत् प्राणवायु समुत्पादक यन्त्राणि तत्संग्राहकाणि अथ च प्रायः सार्धैकलक्षसंख्याकानि रेमडेसिविर इत्याख्य विशेषौषधपुटकानि भारताय प्रापयन्ते। भारते साम्प्रतं यावत् सपाद 16 कोटिसंख्याकाः जनाः भूताः कोरोना रोधक सूच्यौषध प्रयोगाभियानेन समन्विताः। तमिलनाडौ राज्यपालः बनवारीलाल पुरोहितः M.K. स्टालिन् इत्येन मुख्यमन्त्रिपदाय शपथं ग्राहयिष्यति। राजभवन परिसरे स्यात् श्वः शपथग्रहण समारोहः। कोरोना संक्रमण कारणात् लोकसभा विधानसभयोः 11 आसनानां कृते उपनिर्वाचनं भूतं स्थगितम्। निर्वाचन आयोगेन तावत् स्पष्टीकृतं यत् वार्ता विवरणादिषु न स्यात् कथमपि प्रतिबन्धः। अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ विस्तृतीकृताः वार्ताः। अशेष देशे कोरोना महामारीं विरुध्य संघर्षः प्रवर्तते। विगते अहोरात्रावधौ प्रायः 82,000-3,00,000 नूतनानि कोरोना प्रकरणानि समक्षमागतानि। अस्मिन्नेव अवधौ आहत्य 39,438 भूताः। सम्प्रति स्वस्थतामितिः प्रतिशतम् 81.9 सञ्जातास्ति। सम्प्रति आहत्य 39,287,034 कोविड रोगिणः विभिन्नस्थलेषु उपचार्यन्ते। दिल्ल्याम् आयोजिते एकस्मिन् वार्ताहर सम्मेलने केन्द्रीय स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् तादृशानि 12 राज्यानि सन्ति यत्र वर्तमाने कोरोना प्रकरणानि 1,00,000तः अपि अधिकानि सन्ति। अपरतः देशे 24 राज्येषु प्रतिशतं 15 मितादपि अधिकानि कोरोना प्रकरणानि सन्ति। महाराष्ट्रोत्तर प्रदेश दिल्ली गुजरात सदृशेषु राज्येषु संक्रमण प्रकरणेषु काचित् अपचितिः दृश्यते, परन्तु कर्णाटक केरल तमिलनाडु राजस्थान बंगाल सदृशेषु राज्येषु नूतन प्रकरणानि अतितरां वर्धन्ते। महाराष्ट्र में केसेस में रिडक्शन नोट किया गया है। इसी तरह उत्तर प्रदेश में भी, दिल्ली में भी कुछ केसेस में रिडक्शन नोट किया जा रहा है। छत्तीसगढ़ में भी इसी तरह केसेस में रिडक्शन दिखता है। गुजरात, मध्य प्रदेश, तेलंगाना, झारखंड, दमन एंड दीव, लद्दाख, लक्षद्वीप और अंडमान निकोबार, इन स्टेट और केंद्र शासित प्रदेशों में हम देखते हैं कि एक अर्ली साइंस ऑफ रिडक्शन नोट होता है। हालांकि यह बहुत जरूरी है समझना कि एक इन्फेक्शियस डिजीज से जब हम डील करते हैं तो एक दिन की ढिलाई हमें पुरानी परिस्थिति पर या अर्ली फर्दर स्प्रेड ऑफ इन्फेक्शन की दृष्टि में ले जा सकती है। स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् साम्प्रतिकः कोरोना विषाणुः अतितरां संक्रामकः अस्ति। प्रशासनं ब्रूते यत् साम्प्रतिकस्य विषाणोः आहत्य 4 रूपाणि सन्ति यत्र सततं वैज्ञानिकानां दृष्टिः अस्ति। प्रशासनेन एतदपि उक्तं यत् कोरोनायाः तृतीयापि लहरी आगमिष्यति। एतदर्थं च जनाः सुतरां भवेयुः सन्नद्धाः। Phase 3 is inevitable given the high levels of circulating virus. But it's not clear on what time scale this phase 3 will occur. Hopefully, incrementally, but we should prepare for new waves. Previous infections and vaccines will cause adaptive pressure on the virus for new kinds of changes which try to escape. And therefore, we should be prepared scientifically to take care of that.
अस्मिन् कोरोना संकटे भारतीय वायुसेना देशस्य जीवनरक्षिका संवृत्तास्ति। विदेशेभ्यः औषधि सामग्रीं प्राणवायुम् अन्यावश्यकोपकरणानि आनेतुं वायुसेनायाः विमानानि अनारतं गमनागमनं कुर्वन्ति। अस्मिन्नेव क्रमे भारतीय वायुसेनायाः एकं C-17 विमानं मंगलवासरे सायंकाले हिंडन एयरफोर्स बेस स्थलात् उत्प्लुत्य ह्यः ऑस्ट्रेलियायाः पर्थ नगरीं सम्प्राप्तम्। इदानीं विमानमेतत् 4 रिक्तैः क्रायोजेनिक ऑक्सीजन कंटेनर इत्युपकरणैः समं चेन्नईं प्रत्यागमिष्यति। विमानमेतत् पानागढं प्राप्स्यति इति आशास्यते। We need physicians fraternity to come forward to provide teleconsultations to people, to families at home. Those who have acquired infection, जो इन्फेक्शन हो गया उनको सस्पेक्ट है, खांसी है, बुखार है और लगता है कि ये कोरोना ही हो सकता है, उनको विनती है कि डॉक्टर्स अपनी तरीके से टेलीमेडिसिन के द्वारा उन तक पहुंचे और जो डॉक्टर्स की एसोसिएशंस हैं वो मिलके ऐसे कॉल सेंटर या टेलीमेडिसिन राम मनोहर लोहिया चिकित्सालये मेडिकल ऑक्सीजन प्लांट इति चिकित्सकीयं प्राणवायु संयंत्रं स्थापितम्। अनेन अद्य प्रभृति प्राणवायोः आपूर्तिः भविष्यति। राजधान्यां दिल्ल्यां प्राणवायोः न्यूनतां दूरीकर्तुम् अस्मिन् सप्ताहे 5 प्राणवायु संयंत्राणि स्थापयिष्यन्ते। अखिल भारतीयायुर्विज्ञान संस्थानम् अतिरिच्य सफदरजंग चिकित्सालये, लेडी हार्डिंग चिकित्सालये, झज्झरस्थे अखिल भारतीयायुर्विज्ञान संस्थाने च एतादृशानि प्राणवायु संयंत्राणि स्थापयिष्यन्ते। अपरतः भारतीय रेल विभागः अपि अनारतं देशस्य सर्वेषु राज्येषु प्राणवायुं प्रापयति। रेल विभागेन दिल्ल्यै अधुनावधि 700 मीट्रिक टन परिमितादप्यधिकस्य प्राणवायोः आपूर्तिः कृता अस्ति। देशे कोरोना संक्रमण स्थितिं समीक्ष्य केन्द्रीय मन्त्रिमण्डलेन एकः महत्वपूर्णः निर्णयः अस्ति अभिस्वीकृतः। एतदन्तर्गतायाः प्रधानमन्त्री निर्धन कल्याणान्न योजनायाः 3य चरणमनुसृत्य राष्ट्रिय खाद्य सुरक्षा अधिनियमस्य लाभार्थिभ्यः मे-जून मासाभ्यां प्रतिजनं प्रतिमासं च 5 किलोग्राम परिमितम् अन्नं प्रदास्यते। अनया योजनया तावत् 80 कोटि संख्याकाः जनाः भविष्यन्ति लाभान्विताः। भारतीय रिजर्व बैंक इत्यस्य नियन्त्रकेण तावदस्ति इदमुक्तं यत् वयं सततं कोरोना स्थितिं स्मः परिभावयन्तः। तदनुसारं समग्रामेव वित्तीयां परिस्थितिम् अनुकूलयितुम् आपणकादि व्यवस्थां च सुचारुतया सञ्चालयितुं केन्द्रप्रशासनेन सह भारतीय रिजर्व बैंक इत्ययम् अधिकोष विशेषः समन्वयम् अस्ति संस्थापयन्। The immediate objective is to preserve human life and restore livelihoods through all means possible. The second wave, though debilitating, is not insurmountable. As I have said earlier, it is during our darkest moments that we must focus on the light. We have lessons to draw from our experience of last year when as a nation we came together and overcame the once-in-a-generation challenge imposed by the first wave of the pandemic. At the RBI, we stand in battle readiness to ensure financial conditions remain congenial and markets continue to work efficiently. देशे कोरोना महामारीं नियन्त्रयितुं राज्यैः नैके पदक्षेपाः विधीयन्ते। अनेकैः राज्यैः पूर्णागम-निर्गमरोधादेशः प्रवर्तितः। अपरत्र कतिपयैः राज्यैः पूर्वतः प्रवर्तिताः प्रतिबन्धाः भूयोऽपि दृढीकृताः। अतः अस्य परिणामोऽयं यत् अनेकेषु राज्येषु कोरोना प्रकरणेषु अपचितिः दृश्यते। महाराष्ट्र, दिल्ल्युत्तरप्रदेश, छत्तीसगढ़, तेलंगानासु कोरोना संक्रमणमितिः अपचिता, परन्तु कर्णाटक, पश्चिम बंगाल, बिहार, चेन्नई पूर्वोत्तरीय राज्येषु कोरोना प्रकरणानि प्रवृद्धानि एव। भारते साम्प्रतं सपाद 16 कोटि संख्याकाः जनाः भूताः कोरोना रोधक सूच्यौषध प्रयोगाभियानेन समन्विताः। केन्द्रीय श्रम मंत्रालयेन महत्वपूर्णं निर्णयम् अभिस्वीकुर्वता सामाजिक सुरक्षा संहितान्तर्गतेभ्यः लाभार्थिभ्यः
आधारसेवा अनिवार्यास्ति विहिता। विगतवर्षस्य सामाजिकसुरक्षासंहितायाः 240 संख्याका धारा तावत् ह्यः अधिसूचिता जाता। साम्प्रतं मन्त्रालयद्वारा एतत् सुरक्षायोजनायाः सकललाभार्थिजनानाम् आधारभूतं विवरणं संगृह्य बृहती राष्ट्रिया विवरणावली निर्मास्यते। अनेन प्रकल्पेन अन्ताराज्यीयाः श्रमिकास्तावत् विशेषतः भविष्यन्ति उपकृताः इति समाकल्यते। ममता बनर्जी ह्यः मुख्यमन्त्रिपदाय शपथं गृहीतवती। असौ तृतीयवारमस्ति मुख्यमन्त्रिपदासीना इति विशेषः। राज्यपालावासपरिसरे राज्यपालेन जगदीप धनखड़ इत्यनेन ममता बनर्जी मुख्यमन्त्रिपदपरेण शपथवचनेन समन्विती कारिता। तमिलनाडौ राज्यपालः बनवारीलाल पुरोहितः M.K. स्टालिन् इत्येनं मुख्यमन्त्रिपदाय शपथं ग्राहयिष्यति। राजभवन परिसरे स्यात् श्वः शपथग्रहणसमारोहः। एतत् वार्ता संस्करणं सम्पद्यते अधुना। अभिनववार्ताः पुनरादाय समुपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।